येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं सूत्रकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। मुनित्रयं नमस्कृत्य तदुक्तिपरिमाप्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। अत्र सर्वेभ्यः कारकप्रकरणम् इति नवीने वर्गे स्वागतम्। इतः पूर्वं वयम् एतत्तु अद्य प्रथमतया आरभ्यमाणः वर्गः इति तु नास्ति। गत एकवर्षेण वयं भिन्नभिन्नविषयान् अधिकृत्य वयं चर्चां कृतवन्तः। तत्र अत्र अद्य आरभ्य अस्माभिः नवीनः विषयः आरभ्यते तावदेव तत्र वैशिष्ट्यम् एतस्य। कारकप्रकरणम् इति वैयाकरणसिद्धान्तकौमुद्याः कश्चन भागः। तस्मिन् विषये वयम् इदानीं चर्चां कुर्मः। तदत्यन्तः महत्त्वपूर्णः विषयः अस्ति। तर्हि तत्र यदा वयं वैयाकरणसिद्धान्तकौमुदी इति ग्रन्थस्य आरम्भात् पूर्वं किञ्चित् ईषत् मात्रं कारकविषये अहमत्र सूचयामि। तदनन्तरं पुनः वयम् अस्माकं पुस्तकाधारेण ग्रन्थाधारेण वयम् अग्रे गच्छामः। तत्र पठनग्रन्थः वैयाकरणसिद्धान्तकौमुदी इति ग्रन्थात् कारकप्रकरणम् इति भागः। तत्र आवश्यकतानुसारं बालमनोरमा अपि तत्र वयं पश्यामः, तत्त्वबोधिनीमपि पश्यामः। किञ्चित् यत्र कुत्रापि आवश्यकतानुसारं काशिकावृत्तिमपि वयं पश्यामः। यदि आवश्यकता तत्र अस्ति काशिकायाः व्याख्यानयोः न्यासपदमञ्जर्योः अपि वयं यदि आवश्यकता अस्ति तदा भासते तत्र कुर्मः। यदि एकेन व्याख्यानेन तत् पूर्णं भवति, यत्र कुत्रापि मतभेदः अस्ति, तादृशविषयेषु वयम् अन्येषां ग्रन्थानामपि आधारं स्वीकुर्मः इति ग्रन्थ अध्ययनस्य स्वभावः भवेत्। तत्र वयं जानीमः भाषायाः किं वदामः कानिचन सोपानानि सन्ति। कानिचन सोपानानि भाषायाः अध्ययने भवति। तस्मिन् विषये किञ्चित् प्रतिपादयामि। तदनन्तरं वयं ततः कारकम् इति विषयं प्रति वयम् आगच्छामः। तत्र एवमस्ति, अहं किञ्चित् कुत्रचित् मम पाठने यदा ये नवीनाः भवन्ति, ये मम पुरातनाः छात्राः जानन्ति, अहं तत्र द्वित्रिप्रकारक वस्तूनाम् उपयोगं करोमि। कुत्रचित् मम PDF टेक्स्ट् भवति, कुत्रचित् आवश्यकतानुसारम् अहम् इण्टर्नेट् तः अष्टाध्यायी.com इत्यस्य आश्रयं करोमि। कुत्रचित् मया कृत किञ्चित् कानिचन पवर् पायिण्ट्स् भवन्ति, एतेषां त्रयाणां चतुर्णां यत्र आवश्यकता भवति तत्र तु लिखित्वा दर्शयामि अत्र बोर्ड् उपरि। तर्हि एवम् अस्माकं वर्गस्य स्वभावः भवेत्। तद् केवलं भवतां ये नवीनाः सन्ति तेषां ज्ञानाय एतस्य विवरणम्। अस्तु, नाम वयम् अग्रे गच्छामः। तर्हि अत्र प्रथमं तावत् तत्र कारकम् इति किमस्ति इति विषये किञ्चित् प्रतिपादयामि, ईषद् मात्रं प्रतिपादयामि। तदेक इण्डक्शन् वर्गः इव अथवा आरम्भवर्गः इति, अर्थात् किञ्चित् विषयप्रवेशाय किञ्चित् प्रतिपादयामि। तत्र वयं जानीमः, स्क्रीन् शेर् करिष्यामि। इदानीं भवतां पुरतः किञ्चित् स्लैड् उपस्थापितवान् अस्मि, पश्यतु।
एतत् किञ्चित् अस्माभिः द्रष्टव्यम्। अहं केवलम् आधारः यदहं वदामि तस्य आधाररूपेण अत्र किञ्चित् दर्शयामि। एतदपि प्रकाशितपुस्तकेभ्यः स्वीकृतविषयः अस्ति। पश्यतु, तत्र कारकमित्यत्र वयं प्रथमं पश्यामः कस्यामपि भाषायाम्, एतत् संस्कृतमिति किमपि नास्ति, कस्यामपि भाषायां तत्र भाषायाः बिन्दुत्रयं भवति अथवा सोपानत्रयं भवति। तत्र एवमस्ति, प्रथमं यूनिट् इति वयं वदामः, यूनिट् त्रयं भवति। तत्र प्रथममस्ति वर्णः इति। भाषायाः प्रथमभागः वर्णः। तत्र स्वराः अपि भवन्ति, व्यञ्जनानि भवन्ति, भिन्न तत्र वयं जानीमः। तत्र तत्सर्वं प्राथमिकविषयाः, भवन्तः विषयान् भवन्तः जानन्ति। अर्थात् तत्र स्वरवर्णाः भवन्ति, व्यञ्जनवर्णाः भवन्ति, भिन्न तादृश, तत्रापि पुनः भेदाः भवन्ति, व्यञ्जनेषु अपि पुनः तत्सर्वं भवति। तर्हि मूलभूतः अंशः वर्णः इति। वर्णानां क्रमवतां तत्र समूहः इति द्वितीय यूनिट् भवति, पदम् इति भवति। अर्थात् मूलमस्ति, अत्यन्तलघु यूनिट् इति वर्णः। तदनन्तरं क्रमवतां वर्णानां समूहः पदम् इति द्वितीय यूनिट् भवति। पदसमूहः वाक्यम् इति तृतीयः विषयः। तृतीय यूनिट् अथवा तृतीयं सोपानम् इति भवति। एवं सोपानत्रयं भवति। अर्थात् क्रमवतां वर्णानां समूहः पदं, वर्णः इति प्रथम यूनिट् भवति, क्रमवतां वर्णानां समूहः इति पदम् इति द्वितीय यूनिट् भवति। तदनन्तरं पुनः पदसमूहः वाक्यम् इति। पदसमूहः वाक्यम् इति एकं प्राथमिकं विवरणम्, अत्यन्तं प्राथमिकं विवरणं। तद् वस्तुतः पूर्णतः तद् सत्यं नास्ति, केवलं पदसमूहः वाक्यम् इति न, परन्तु वयं तद् वर्गान्तरेषु कालान्तरे वयं तं विषयं वयं पठामः। सद्यस्थितौ आरम्भदिवसे इदानीं पदसमूहः वाक्यम् इति वयं प्राथमिकं तत् स्वीकुर्मः। तदनन्तरं पुनः पश्यतु, केवलं वर्णः अभीप्सम् अर्थं बोधयितुं न शक्नोति। केवलं पदमपि सर्वदा अर्थबोधकं न भवति। पूर्ण अर्थं बोधयितुं न शक्नोति पदमपि। अभीप्सितम् अर्थं बोधयितुं वाक्यमेव अपेक्षितं भवति। कुत्रचित् भवन्तः वदन्ति, यदा वयं ट्राफिक् सिग्नल्स् पश्यामः तत्रापि किञ्चित् अर्थं बोधयति, न बोधयति इति न। कुत्रचित् गृहस्य पुरतः एक शुनकस्य चित्रं स्थापयति, तदपि अर्थं बोधयति, अर्थं न बोधयति इति न। परन्तु तत्र सर्वत्र मर्यादा अस्ति। तत्र शुनकः अस्ति, बिवेयर ऑफ डॉग इति कृत्वा एकं चित्रं स्थापयति, परन्तु सः शुनकः इदानीं निद्राति वा, सः बहिः भ्रमति वा, किं करोति इति चित्रेण वयम् अवगन्तुं न शक्नुमः। तस्य अर्थबोधसामर्थ्यं, बोधनसामर्थ्यं नास्ति। तत् केवलम् एक पर्टिक्युलर् अर्थं तत्र बोधयति, एकं सामान्यं तत्र एक विशिष्टम् अर्थं बोधयति, परन्तु तद् ततः अग्रे इतस्ततः गन्तुं वयं न शक्नुमः। तस्य मर्यादा अस्ति। यदि पूर्णरूपेण अभीप्सितम् अर्थं बोधयितुं वाक्यमेव आवश्यकं भवति। वाक्येन विना पूर्णरूपेण अभीप्सितम् अर्थं बोधयितुं वयं न शक्नुमः। येन केनापि प्रकारेण न शक्यते। तत्र अन्येषु सर्वेषु उपायेषु तत्र मर्यादा अस्ति, तत् न शक्यते। तर्हि तस्मात् अभीप्सितम् अर्थं बोधयति वाक्यम्। अतः तस्मादेव इदानीम् अहं कारकम् इति विषयस्य महत्त्वं किमस्ति, तस्य अध्ययनस्य आवश्यकता का इति वयं पश्यामः। तर्हि तत्र एवमस्ति, तस्मादेव शब्दप्रपञ्चे वाक्यमेव प्राधान्यम् आवहति। वाक्येन विना किमपि न भवति इति तस्य आशयः। तर्हि एतद् भवन्तः इदानीं ज्ञातवन्तः। इत्युक्ते क्रमवतां वर्णानां समूहः पदं, पदसमूहः वाक्यम्, अभीप्सितमर्थं वाक्यं बोधयति। अतः शब्दप्रपञ्चे वाक्यमेव प्राधान्यम् आवहति इति। परन्तु अत्र एकमस्ति, विषयः अस्ति। अत्र पश्यतु, पुनरेकवारं वयं वाक्यात् पृष्ठतः गच्छामः। यदि
वाक्यं किन्तु पदम् अन्तरा वाक्यं न भवति। वाक्यम् आवश्यकं, वाक्यं करणीयं चेत् पदम् अनिवार्यं, पदम् अन्तरा वाक्यं न भवति। अनन्तरं पदस्य विषये ऋते वर्णेभ्यः पदं नास्ति। वर्णान् विहाय तु पदं तु न भवति। तस्मात् पदवर्णमपि आवश्यकं। तर्हि किं किमस्ति? पदम् अन्तरा वाक्यं न भवति, ऋते वर्णेभ्यः पदं नास्ति। अतः व्याकरणे वर्णनिमित्तानि कार्याणि पदनिमित्तानि कार्याणि च सन्ति। एतत् स्पष्टम्। अर्थात् वर्णनिमित्तककार्याणि अपि भवन्ति, पदनिमित्तककार्याणि अपि भवन्ति। वयं जानीमः, वयं किञ्चित् पठितवन्तः, वयं जानीमः वर्णनिमित्त सन्धिकार्याणि। यदा वयं वैयाकरणसिद्धान्तकौमुदीं स्वीकृत्य पश्यामः चेत् तत्र पश्यति सन्धि, अच्सन्धिप्रकरणं, हल्सन्धिप्रकरणं, विसर्गसन्धिप्रकरणम् इत्यादि दृश्यते। तत्र किं प्रतिपादयति? वर्णसम्बन्धी कार्याणि प्रतिपादयति। तर्हि तस्य आशयः सन्धिकार्याणि वर्णनिमित्तकानि इत्याशयः तस्य। सन्धिकार्याणि इति वर्णनिमित्तकानि कार्याणि भवन्ति। तदनन्तरं पुनः अग्रे वयं गच्छामः। तदनन्तरं तत्र एवमस्ति, पदनिमित्तानि कार्याणि च भवन्ति। पदनिमित्तानि कार्याणि इत्युक्ते तत्र वयं जानीमः समासादिकं, समासादिककार्याणि पदनिमित्तानि कार्याणि भवन्ति। यदा तत्र कृदन्तप्रकरणं वा भवतु, अन्यथा तद्धितप्रकरणं वा भवतु, समासप्रकरणं वा भवतु, अन्य यानि कानि तादृशपदसम्बन्धी विषयाः, तत्र सर्वत्र पदव्युत्पत्तिं दर्शयति। तत्र सर्वत्र पदविषयकं शास्त्रं प्रतिपादयति। पदं तत्र पदस्य वैशिष्ट्यं किं भवति, कथं भवति। यदा वयम् अजन्तपुल्लिङ्गप्रकरणं स्वीकुर्मः, तत्र रामः इति पदं तस्य व्युत्पत्तिं दर्शयति। कथं रामशब्दः, रामशब्दात् कथं प्रथमा एकवचनं भवति, तत्र कथं प्रत्ययः भवति, प्रत्ययाः कुतः कुतः भवन्ति इत्यादि। अनन्तरं वयम् अपरत्र गच्छामः तिङन्तप्रयोगेषु, तत्रापि एवमेव अस्ति। तत्रापि अधिकारं दर्शयति, धातोः इति अधिकारः, धातोः के प्रत्ययाः भवन्ति इत्यादि विषयाः तत्रापि प्रतिपादयन्ति। एतत् सर्वं पदनिमित्तकानि कार्याणि इति। तर्हि व्याकरणस्य इदानीं प्रथमभागः इति अध्ययनस्य सन्धिकार्याणि, वर्णनिमित्तककार्याणि। द्वितीयः भागः तत्र किं भवति? समासादीनि पदनिमित्तकानि कार्याणि। तर्हि अनन्तरं पुनः ततः अग्रे वयं यदि गच्छामः, तृतीयः भागः भवति वाक्यमवलम्ब्य प्रवृत्तानि भवन्ति कारकाणि। कारकाणां स्वभावः नाम किमस्ति? कारकाणां शास्त्रं, कारकविवरणम् इत्युक्ते तत् किं भवति? तत् वाक्यमवलम्ब्य अस्ति। वाक्ये कथं प्रयोगः भवति, एतेषां वाक्यरचनायां के नियमाः सन्ति, वाक्यरचना विषये तत्र वैशिष्ट्यं किं किं भवति, तत्र तद् एकैकस्याः भाषायाः वैशिष्ट्यं भवति। कारकम् इति, कारकमिति समानं न भवति। पदं कदाचित् समानं भवति, वर्णाः समानाः भवन्ति, कारकं कदापि समानाः न भवन्ति। तेन कारणेन वयं सर्वदा वदामः, भवन्तः इदानीम् अत्र ये उपविष्टाः सन्ति, भवतां सर्वेषां मातृभाषाः भिन्नाः भवन्ति। तस्मात् संस्कृत संभाषण संदर्भे वा संस्कृत लेखन संदर्भे वा वयं प्रथमं यद् वदामः, भवन्तः प्रादेशिक भाषायां चिन्तनं कृत्वा तस्य ट्रान्स्लेशन् न करोतु संस्कृते इति। तर्हि समस्या भवति। कारके पूर्णरूपेण फ्लॉप भवति। कारकं संस्कृतस्य एक वैशिष्ट्यमस्ति। यदा उदाहरणाय अहं गृहं गच्छामि इति वदति चेत्, यदि प्रादेशिकभाषायां तद् वदामि चेत् अहं गृहे गच्छामि इति वक्तव्यं भवति। तत्र सप्तमी भवति, अधिकरणार्थे भवति प्रयोगः। मी घरी जातो इति मराठीभाषायां वदति। तर्हि घरी इति तद् यदि मम मातृभाषायां वा भवतु, मराठीभाषायां वा भवतु, हिन्दीभाषायां भवतु, कुत्रापि वा भवतु, तत्र तदेव अधिकरणार्थे भवति। परन्तु संस्कृते तु तथा न भवति। तत्र तु कर्मणि भवति तस्य प्रयोगः। तत्र अहं गृहं गच्छामि इति प्रयोगः भवति। तर्हि एतद् एकैकस्य भाषायाः कारकदृष्टिः किञ्चित् भिन्ना भवति।
कारकदृष्टिः किञ्चित् भिन्ना भवति। कुत्र अस्माकं भाषायां समस्या कुत्र भवति इत्युक्ते सामान्यतः वयं प्रादेशिकभाषायाः कारकम् अस्माकं मुखे सर्वदा भवति, मनसि भवति बहूनां वर्षाणाम् अभ्यासेन। परन्तु यदा भवन्तः तद् संस्कृते प्रयोगं कर्तुं शक्नुवन्ति तस्याः भाषायाः तस्य व्याकरणस्य प्रभावः भवति मनसि। तेन कारणेन ट्रान्स्लेशन् भवति, भाषान्तरे दोषाः भवति। तर्हि एतत् किञ्चित् भवन्तः आरम्भे चिन्तयन्तु, कारकमिति भाषायाः वैशिष्ट्यं तत् किञ्चित् भिन्नमेव भवति। तत्र एकैकस्याः भाषायाः तत्र वैशिष्ट्यं भवति। तस्मात् वाक्यम् अवलम्ब्य प्रवृत्तानि भवन्ति कारकाणि। कुत्रचित् कामन् भवति, यदा कारकमिति कामन् एव भवति, अधिकरणं वा कर्म वा यद्, परन्तु कस्मिन् अर्थे कदा कथं प्रयोगः इति विषये भेदः भवति। रैट्। तदनन्तरं तत्र वाक्यम् अवलम्ब्य प्रवृत्तानि तत्र किं भवति इति उक्तं कारकाणि भवन्ति। कारकसम्बन्धीनि कार्याणि च इति तत्र उक्तम्। एतत् सर्वं तत्र कारकविषयक सम्बन्धी विषयाः इति उच्यते तत्र। तर्हि अत्र वाक्यम् अवलम्ब्य प्रवृत्तानि भवन्ति कारकाणि, कारकसम्बन्धीनि कार्याणि च साक्षात् परम्परया वा वाक्यानि संस्कर्तुम् एव व्याकरणं प्रवृत्तम् इति अस्ति। तत्र किमर्थं साक्षात् डायरेक्ट् वा परम्परया वा वाक्यानि संस्कर्तुं, वाक्यानि उत्तमरूपेण तत् संस्कृत्य तत् प्रतिपादयितुं संस्कर्तुमेव व्याकरणं प्रवृत्तम् इति अस्ति। सम्प्रति कारकाणि कारकसम्बन्धीनि कार्याणि च इह प्रस्तूयन्ते इति अस्ति। एतत् केवलम् एक इंट्रोडक्टरी विषयः अस्ति। तत्र किञ्चित् वयं वाक्यम् इति विषये, तदनन्तरं किञ्चित् कारकस्य कथं स्वभावः इति विषये च वयं किञ्चित् अत्र पश्यामः। तदनन्तरं वयं पुनः तत्र अग्रे गच्छामः। पश्यतु, अत्र वाक्यम् इति अस्ति। तदा अहं पूर्वम् उक्तवान् पदसमूहः वाक्यम् इति अहम् उक्तवान्। तदा अहम् एकं वाक्यं विशेषतया भवतां पुरतः उपस्थापितवान्। एतदेकं प्राथमिकं विवरणम् अस्ति इति अहम् उक्तवान्। इदानीं वयं रियलि पश्यामः, एक वाक्यम् इत्युक्ते किं भवति, किं नाम वाक्यम् इति अस्ति। तस्य उत्तरमस्ति कारकान्विता क्रिया वाक्यम् इति वाक्यस्य विवरणमस्ति। वाक्यस्य डेफिनिशन् नाम कारकान्विता क्रिया इति अस्ति। कारकान्विता क्रिया इत्युक्ते तत् कथं भवति इति प्रश्नः। कथं भवति, यदा तत्र उदाहरणाय पश्यतु, तत्र वाक्यमस्ति मृगः धावति, मृगो धावति इति एकं वाक्यं। द्वितीयं वाक्यमस्ति छात्रः श्लोकं पठति इति द्वितीयं वाक्यं। तृतीयं वाक्यमस्ति तत्र सः कटे उपविशति इति वाक्यत्रयं तत्र अस्ति। मृगो धावति, छात्रः श्लोकं पठति, सः कटे उपविशति इति वाक्यत्रयं तत्र अस्ति। येषु प्रथमवाक्ये कर्तृकारकेण अन्विता धावनक्रिया इति अस्ति। अर्थात् तत्र धावति इति क्रिया, धावति इति क्रियायां तत्र किमस्ति, तत्र धावति इत्यनेन कर्तृकारकः अर्थात् धावति इत्य कर्तरिप्रयोगः, धावनक्रिया अस्ति। तत्र कर्तृकारकेण अन्विता अस्ति धावनक्रिया इत्युक्ते तत्र धावति, मृगः धावति इति, मृगः इत्यस्य धावति इत्यनेन सम्बन्धः भवति। तत्र कर्तृकारकत्वम् अस्ति। तत्र मृगः अस्मिन् वाक्ये कर्ता, मृगः अस्मिन् वाक्ये कर्ता अस्ति चेदपि, परन्तु क्रिया कर्तरि प्रयोगे क्रिया अस्ति इति कृत्वा तत्र कर्तारं दर्शयितुं तत्र तृतीया विभक्ति नास्ति। तद् यदा वयम् अग्रे कर्तुरीप्सिततमं कर्म, अनन्तरं तत्र कर्मणि द्वितीया, अनन्तरं तत्र किं वदामः कर्तृकरणयोः तृतीया इति सूत्राणां विवरणसन्दर्भे अहम् एतस्य अधिकं विवरणं करिष्यामि। द्वितीयं वाक्यं छात्रः श्लोकं पठति इति द्वितीयं वाक्यं। तत्र एवमस्ति, छात्रः श्लोकं पठति इत्यत्र वैशिष्ट्यं नाम कर्तृकारकेण अत्र किम् अस्ति,
छात्रः इति कर्तृशब्दः कर्तृपदमपि अस्ति, श्लोकम् इति कर्मपदमपि अस्ति, पठति इति क्रिया अस्ति। तत्र पश्यतु धावति इति प्रथमं, तत्र तेन सह मृगः इति अन्वितमस्ति। द्वितीयवाक्यस्य क्रियापदमस्ति तत्र पठति, तत्र श्लोकम् इति कर्मकारकस्यापि अन्वयः अस्ति, तत्र छात्रः इति कर्तृकारकस्यापि अन्वयः अस्ति इति सामान्यविवरणं करोमि। पश्यतु, तर्हि तत्र कीदृशी क्रिया अस्ति, तत्र कर्म अन्विता क्रियापि अस्ति, कर्तृ अन्विता क्रियापि अस्ति सा, अर्थात् तत्र द्वयमस्ति। किं किम् अस्ति? कर्तृकारकेण कर्मकारकेण च अन्विता पठनक्रिया इत्यर्थः तस्य। तृतीयं वाक्यं पश्यतु, तत्र सः इति अस्ति, कटे इति अस्ति, उपविशति इति अस्ति, उपविशति इति अस्ति। तर्हि सर्वेषामपि पदानां कुत्र अन्वयः भवति? क्रियापदेन सह अन्वयः भवति। उपविशति इति उक्तम्। उपविशति इति उक्ते सति तत्र किं किम् अस्ति? सः इति कर्तृकारकमस्ति, कटे इति अधिकरणकारकमस्ति, तर्हि कर्तृकारकेण अनन्तरम् अधिकरणकारकेण अन्विता उपवेशनक्रिया इति अस्ति। तर्हि तदेव पूर्वम् अस्माभिः उक्तं कारकान्विता क्रियावाक्यम् इति। इत्युक्ते क्रियावाक्यं भवति, कारकान्विता क्रियावाक्यं भवति, क्रियां विना वाक्यं तु न भवति। तदेव अहं पूर्वम् उक्तवान्, किं पदसमूहः वाक्यम् इति एकं सामान्यं लक्षणमस्ति, परन्तु यदा गजः, बालः, सूर्यः, कमलम् इति बहूनि पदानि वयं योजयामः, तेन किं न भवति? तेन वाक्यं न भवति। बहुभिः पदैः केवलं वाक्यं न भवति, कारकान्विता क्रियावाक्यं भवति। परन्तु सामान्यविवरणाय, कारणं तत्र सर्वाणि अपि पदानि एव सन्ति। मृगः इत्यपि पदमस्ति, धावति इत्यपि पदमस्ति, छात्रः श्लोकां पठति इति पदत्रयमस्ति। तस्मात् प्राथमिकस्तरे पदसमूहः वाक्यम् इति वक्तुं शक्नुमः, परन्तु शास्त्रीयविवरणे तथा वक्तुं न शक्यते। तत्र एवं वक्तव्यं भवति, कथं? तत्र कारकान्विता क्रियावाक्यम् इति तत्र वक्तव्यं भवति। तर्हि एतत् भवद्भिः अवगतं स्यात् इति मन्ये। वाक्यस्य लक्षणमस्ति एतत् कारकान्विता। एतदेव शास्त्रे किञ्चित् कस्यापि किञ्चित् म्यूट् कुर्वन्ति चेत् वरं भवति। मैक् आफ् करोतु, कस्यापि ध्वनिः आयाति अत्र, ममैव ध्वनिः मह्यम् आयाति। तत्र पश्यतु, एवमस्ति, तृतीये कर्तृकारकेण अधिकरणकारकेण च अन्विता उपवेशनक्रिया इति अभवत्। तर्हि इदानीं तत्र स्पष्टता जाता इति मन्ये। तदनन्तरं वयम् अग्रे गच्छामः। इदानीम् अस्माकम् अध्ययनस्य विषयः अस्ति कारकम् इति अस्ति। कारकम् इति अस्माकम् अध्ययनस्य विषयः। तत्र तस्य कारकम् इत्यस्य विवरणम् इदानीं वयं पश्यामः। तस्य शब्दस्य व्युत्पत्तिं भवन्तः जानन्ति इति मन्ये। कीदृशः शब्दः अयं? कीदृशः शब्दः? कृत् प्रत्ययान्तः शब्दः खलु। कृत् प्रत्ययान्तः शब्दः एषः। भवतां यदि भवन्तः यत्किमपि वक्तुम् इच्छन्ति, भवतां स्वातन्त्र्यमस्ति, तत्र तद् मैक् आन् कृत्वा अपि वक्तुं शक्नुवन्ति यदा प्रतिक्रियाः। प्रश्नाः तु अन्ते यदि आवश्यकम्, अन्यथा मम कृते भवन्तः तद्गणेपि प्रश्नाः प्रष्टुं शक्नुवन्ति। तर्हि कारकम् इति शब्दस्य व्युत्पत्तिं वयं पश्यामः। कारकम् इति कः धातुः भवति? तत्र कृ इति धातुः भवति। कृ धातोः अयं निष्पन्नः शब्दः। कृ धातोः कः प्रत्ययः? कृ धातोः न्वल् प्रत्ययान्तः शब्दः। न्वल् प्रत्ययान्तः शब्दः। न्वल् प्रत्यये तत्र वु इति भवति। कृ प्लस् वु, तस्मात् किं भवति? वु इत्यस्य अक इति आदेशः भवति। तर्हि कृ अक इति भवति। कृ अक इति भवति चेत् तत्र किं भवति? कृ इत्यस्य वृद्धिः भवति, तर्हि कार् इति भवति। तत्र कारकम् इति शब्दस्य जानन्ति भवन्तः, अहं जानामि, तथापि किञ्चित् कौतुकाय उक्तवान् तावदेव।
तत्र तत्र भवन्तः द्रष्टुं शक्नुवन्ति कथं भवति एकम् एवं एवं भवति तस्य एकक्षणं तस्य कृ इति तत्र धातु मूलतः तस्य धातुः कृ इति भवति तस्मात् एकः प्रत्ययः भवति मूलतः यदा कृत् प्रत्ययः नुल् तृचौ इति अस्ति न इति तत्र एवम् अहं दर्शयामि भवते एवम् एवम् एषः प्रत्ययः अस्ति मूलतः एषः प्रत्ययः अस्ति अस्मिन् प्रत्यये नकारस्य लोपः भवति लकारस्य अपि लोपः भवति तर्हि तत्र भवति एवं कृ अनन्तरं णु इति क्षम्यतां वु इति भवति वु इति भवति पश्यतु एवं भवति तत्र युवोरनाकौ इति एकं सूत्रं कदाचित् भवन्तः पठितवन्तः स्युः कृतन्तप्रकरणे तत्र कृ तस्य स्थाने किं भवति अक इति एक आदेशः भवति वो इत्यस्य स्थाने आदेशः तदनन्तरं पुनः एक नित्य नित्यपरे भवति चेत् तत्र वृद्धिः भवति तर्हि वृद्धिः भवति चेत् किं भवति कार् इति भवति कार् अत्र वृद्धिः भवति ऋकारस्य वृद्धिः भवति चेत् उरण्डपरः तर्हि अक इति भवति पश्यतु तर्हि कार् अक एवं मिलित्वा कारक इति भवति तस्मात् प्रथमा एकवचने सुप्रत्ययः नपुंसकलिङ्गे तत्र किं भवति नपुंसकलिङ्गे सुप्रत्ययस्य स्थाने तत्र अम् इति आदेशः भवति अम् इति आदेशः भवति अम् इति आदेशः भवति तदनन्तरम् अमि पूर्वः इति एकं सूत्रमस्ति तेन पूर्वरूपे एकादेशः भवति तर्हि कारकम् इति शब्दस्य व्युत्पत्तिः भवति केवलं कौतुकाय उक्तवान् कारकम् इत्युक्ते कथं तस्य शब्दस्य व्युत्पत्तिः भवति इति अत्र दर्शितवान् एवं कारकम् इति शब्दस्य व्युत्पत्तिः अस्ति तर्हि एतद् अस्माकम् इदानीं वयं पुनः अस्माकं विषयं प्रति एव गच्छामः तत्र पश्यतु किं नाम कारकम् इति तस्य डेफिनिशन् किम् अस्ति कारकम् इत्यस्य कारणम् अत्र कारकम् अनन्तरं कारकान् द्योतयितुं विभक्ति इति क्रमः अस्ति कारकं भवति कारकाणि द्योतयितुं तत्र किं भवति विभक्तयः भवन्ति विभक्तीनां विषये अनन्तरं वदामि विभक्तीनां विषये तु प्रतिपादयामि तदनन्तरम् एतस्य क्रमानुसारं यदा वैयाकरणसिद्धान्तकौमुदी मध्ये केवलं कारकम् इत्येव न उच्यते तत्र कारकमपि प्रतिपाद्यते तद्योतयितुं विभक्तीनामपि प्रयोगः अस्ति तस्मादेव तत्र प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति आरम्भः अर्थात् तत्र विभक्ति अपि भवति कारकमपि भवति केवलं कारकम् इति दर्शयितुं न शक्यते किं नाम कारकम् इति विषयः कारकं किं नाम कारकं तस्य उत्तरमुक्तं किमुक्तं क्रियान्वयी कारकं कारकस्य प्राथमिकं लक्षणं नाम क्रियान्वयी कारकं क्रियया सह अन्वयः भवति यस्य तत् कारकं भवति क्रियया सह यदि अन्वयः नास्ति तत् कारकं न भवति यदा सामान्यतः वयं वाक्येषु वयम् एतत् पश्यामः द्रष्टुं शक्नुमः दर्शयामि क्रियान्वयः इति क्रियान्वयी कारकं क्रियान्वयत्वं नाम किमस्ति क्रियान्वयः नाम क्रियायाः अन्वयः क्रियान्वयः क्रियायाः अन्वयः क्रियान्वयः अन्वयः नाम किमस्ति सर्वदा वयम् अन्वयं करोतु इति वदामः अन्वयः नाम किमस्ति अन्वयः इति बहु किमपि नास्ति सम्बन्धः इत्यर्थः अन्वयः नाम सम्बन्धः अन्वयः सम्बन्धः वयं वदामः श्लोकान् पठित्वा तस्य अन्वयं करोतु इत्युक्ते तत्र क्रियया सह सर्वेषां शब्दानां कथं सम्बन्धः अस्ति इति दर्शनीयं तावदेव अन्वयः इत्युच्यते तत्र वयं अन्वयः इति तदेव यदा एकं श्लोकं पठति तत्र अन्वयार्थं वयं किं पश्यामः प्रथमं तु तत्र तस्य एतत् पश्यामः तत्र क्रियापदं किमस्ति इति पश्यामः क्रियापदेन सह अन्येषां शब्दानां वयं योगं कुर्मः सम्बन्धं कल्पयामः सम्बन्धं कल्पयित्वा वयं तत्र दर्शयामः एवम् एतस्य प्रयोगः अस्ति इति तर्हि तदेव अन्वयः इति अन्वयः नाम सामान्यरूपेण सम्बन्धः इत्यर्थः
अनन्तरं तत् केवलं व्याकरणे एव सम्बन्धः इति शब्दस्य प्रयोगः भवति इत्यपि नास्ति। अन्वयसम्बन्धः तु पारिवारिकसम्बन्धः अपि अस्ति। यदा वयं कालिदासस्य रघुवंशं पठामः तत्र कालिदासः वदति रघूणाम् अन्वयं वक्ष्ये इति। रघूणाम् अन्वयं वक्ष्येति। तत्रापि एवं रघूणाम् अन्वयं वक्ष्ये इत्युक्ते किमस्ति? रघु परम्परायां के कथं सम्बन्धिताः भवन्ति इति सम्बन्धं दर्शयन्ति। तत्र प्रथमम् एषः दिलीपः, तस्य अनन्तरम् एषः इत्यादि अन्वयं तत्र दर्शयति, सम्बन्धं दर्शयति इति रघूणाम् अन्वयं वक्ष्येति। तर्हि अन्वयशब्दः इति केवलं तद् व्याकरणसम्बन्धी इति किमपि न, अन्वयः लोके प्रयोगः अस्ति। अन्वयः इत्युक्ते सम्बन्धः इत्यर्थः। क्रियायाः अन्वयः क्रियान्वयः। क्रियान्वयः अस्य अस्ति इति क्रियान्वयी। क्रियान्वयी इत्यस्य क्रियान्वयः अस्य अस्ति इति तत्र बहुव्रीहिसमासः। क्रियान्वयः अस्य अस्ति इति क्रियान्वयी इति तत्र क्रियान्वयी इति शब्दः भवति। तत्र क्रियान्वयः, क्रियायाः अन्वयः क्रियान्वयः, क्रियान्वयः अस्य अस्ति इति क्रियान्वयी। यः क्रियया अन्वेति अथवा संबंधं प्राप्नोति सः कारकम् इत्युच्यते इति फलितार्थः। अर्थात् यत्किमपि यस्य कस्यापि क्रियया सह सम्बन्धम् अस्ति तत् कारकम् इति फलितार्थः। क्रियया सह सम्बन्धः नास्ति तर्हि कारकं न भवति। वाक्ये क्रियया सह यदि सम्बन्धः नास्ति तर्हि तत् कारकं न भवितुम् अर्हति। तत्र एतत् कारकस्य सामान्यं लक्षणम्। पुनः वयम् अग्रे गच्छामः। तत्र पश्यतु, यथा तत्र उदाहरणानि अपि, कानिचन उदाहरणानि अपि अत्र दर्शितानि सन्ति। तत् कारकं कथं भवति इति विषये। पाचकः पचति इति अस्ति। पाचकः पचति इति अस्ति। अत्र पाचकः किं भवति? पाकक्रियायाम् अन्वेति। पाचकस्य अन्वयः कुत्र भवति? पाचकः पाकक्रियायाम् अन्वेति। अतः पाचकः इति कारकं। तस्य शब्दस्य, पाचकः इति शब्दस्य पचति इत्यनेन सह सम्बन्धः अस्ति, अन्वयः अस्ति। तेन कारणेन पाचकः कारकं। तच्च प्रकृते किं कारकं भवति? कर्तृकारकं भवति। तत्र सम्बन्धः कर्ता इति, कर्तृसम्बन्धः। तत्र कर्तृसम्बन्धः, तस्मात् कर्तृकारकम् इति वयं वदामः। कर्तृकारकम् इति वदामः। सम्बन्धः अस्ति। कीदृशः सम्बन्धः अस्ति इति कारकद्वारा, तदेव कारकमिति। द्वितीयं वाक्यं पश्यतु। गां स्पृशति इति द्वितीयं वाक्यम्। अत्र क्रिया अस्ति स्पर्शनक्रिया। गां स्पृशति इत्यत्र स्पर्शनक्रिया अस्ति। अत्र गौः इति स्पर्शनक्रियायाम् अन्वेति। गौः इति स्पर्शनक्रियायाम् अन्वेति। अतः गौः इति सा कारकं। तच्च प्रकृते कर्मकारकं भवति। कर्मसम्बन्धः भवति, तत्र कर्मकारकं भवति। तृतीयं वाक्यं पश्यतु। परशुना छिनत्ति। परशुना छिनत्ति इति तृतीयं वाक्यम्। अत्र परशुः चेतनक्रियायाम् अन्वेति। परशु इति आयुधविशेषः। परशुः चेतनक्रियायाम् अन्वेति। क्रिया चेतनक्रिया, तर्हि अतः कारकम्, अन्वयः अस्ति। तच्च प्रकृते किं कारकं? करणकारकं भवति। बालाय फलं ददाति इति अग्रिमं। बालाय फलं ददाति इति। अत्र बालः दानक्रियायाम् अन्वेति। अतः बालः कारकं। तच्च अत्र किं कारकं भवति? प्रकृते सम्प्रदानकारकम् इत्युच्यते। तत् किं, कथं कर्मकारकस्य लक्षणं किं, करणकारकस्य लक्षणं किम्, अथवा सम्प्रदानकारकं नाम किम् इत्यादि अस्माकम् अध्ययनविषयः। बालाय फलं ददाति। अत्र बालः दानक्रियायाम् अन्वेति। अतः बालः इति कारकम् इति अस्ति, सम्प्रदानकारकम्। प्रासादात् पतति। अत्र प्रासादः पतनक्रियायाम् अन्वेति। प्रासादः पतनक्रियायाम् अन्वेति। तर्हि प्रासादात् पतति इत्यत्र पतति इति क्रियया सह प्रासादात् इत्यस्य अन्वयः अस्ति। अतः प्रासादः कारकं। किं कारकम् अस्ति? तत्र तच्च अपादानकारकम् इति अपरम्। तदनन्तरम् अन्तिमं षष्ठं वाक्यं
पीठे उपविशति इति अस्ति। पीठे उपविशति, पीठे उपविशति इत्यत्र तत्र किं भवति? कर्तृकारकं तत्र पीठे उपविशति इति पीठम् इति उपवेशनक्रियायाम् अन्वेति। अत्र पीठम् इति तत्र किं भवति? कारकं भवति। तच्च प्रकृते अधिकरणकारकम् इति। तर्हि भवन्तः पश्यन्तु एकवारम् अस्माभिः अध्ययनीयाः विषयाः किं किम् अस्ति? कारकाणि कर्तृकारकं, कर्मकारकं, करणकारकं, सम्प्रदानकारकं, तदनन्तरम् अपादानकारकं, तदनन्तरम् अधिकरणकारकम् इति षड् कारकाणि मूलतः अस्माकम् अभ्यासस्य विषयः। तर्हि इदानीम् अस्माभिः एतत् सर्वं ज्ञातं। कारकं नाम किं भवति? क्रियान्वयी कारकं भवति। क्रियान्वयत्वं यत्र नास्ति तत्र कारकत्वं न भवति। आहत्य षड् कारकाणि भवन्ति। कारकाणि द्योतयितुं, कारकाणां तत्र द्योतनार्थं, कारकाणाम् अभिव्यञ्जनार्थं वयं विभक्तीनां प्रयोगं कुर्मः। विभक्ति प्रयोगेण तत्र कारकस्य अभिव्यञ्जनं भवति। तदर्थम् एतद् भवति। किञ्चित् एकम् इतोपि एकं कर्तृकारकं तत्र एवमस्ति। कर्तृकारकं क्रियायां साक्षात् अन्वेति। अन्यानि कारकाणि तु परम्परया क्रियायाम् अन्वयं प्राप्नुवन्ति इति ज्ञेयम्। तदेकः महत्वपूर्णविषयः। डैरेक्ट् सम्बन्धः, कर्तृकारकं डैरेक्ट् क्रियया सह साक्षात् सम्बन्धः। अन्येषां कारकाणां कथं भवति? परम्परया भवति। परम्परया भवति। कः, कां, केन, कस्मै, कुत्र इत्यादि तत्र प्रश्नवाचकशब्दाः एतस्य उदाहरणं। तत्र केवलम् एतत् इतोपि एकविषयं दृष्ट्वा वयम् अस्माकम् अग्रे गच्छामः। पश्यतु, भवतां पुरतः एकं चित्रं दृश्यते। अत्र एकं वाक्यमपि अस्ति। तत्र पश्यतु, एतदेकवारं वयं पश्यामः। अत्र ददाति इति क्रियापदम् अस्ति। ददाति इति एकं क्रियापदम् अस्ति। ददाति इति क्रियापदस्य कथम् अन्येषां शब्दानां तत्र अन्वयः इति, अन्येषां पदानां तत्र अन्वयः कथं भवति इति तत्र विवरणं दर्शितमस्ति। तत्र पश्यतु, कः ददाति इति एकैकस्य अन्वयः कः, कां, केन, कस्मै, कस्मात्, कुत्र इति ददाति इति तत्र प्रश्नाः अपि उल्लिखिताः सन्ति। तत्र पश्यतु, प्रथमं कर्ता ददाति इति अस्ति। तर्हि तत्र कर्ता भवति राजा। राजा ददाति इति वाक्यं। राजा ददाति इति यदा पश्यतु, राजा ददाति इति अभवत्। कां ददाति इत्यस्य तत्र उत्तरमुक्तं। तत्र किमस्ति? गां ददाति इति अस्ति। केन ददाति? हस्तेन ददाति इति। कस्मै ददाति? विप्राय ददाति इति अस्ति। कुतः ददाति इति? गोष्ठात् ददाति। कस्मात् ददाति? गोष्ठात् ददाति इति। कुत्र ददाति? गंगातीरे ददाति। तर्हि पश्यतु, राजा ददाति, राजा गां हस्तेन विप्राय गोष्ठात् गंगातीरे ददाति इति पूर्णं वाक्यं। राजा ददाति इति तत्र डायरेक्ट् अन्वयः। राजा ददाति इति अन्य सर्वं परम्परया अन्वयः भवति। परम्परया इति राजा गां ददाति, राजा गां हस्तेन ददाति। ददाति इति राजा एव ददाति। तत्र एवमस्ति, कारणं तत्र व्यापाराश्रयः अत्र राजा एव, कारणं सः एव करोति। तत्र तस्मिन् विषयम् अनन्तरं प्रतिपादयामि। राजा गां ददाति, हस्तेन ददाति। राजा गां हस्तेन विप्राय ददाति। राजा गां हस्तेन विप्राय गोष्ठात् ददाति। राजा गां हस्तेन विप्राय गोष्ठात् गंगातीरे ददाति इति वाक्यं पूर्णं जातम्। तर्हि इदानीम् अत्र एताः विभक्तयः तत्र आगताः। पश्यतु, कारकाणि आगतानि। तत्र कर्मकारकमपि अस्ति, करणकारकमपि अस्ति, अनन्तरं तत्र सम्प्रदानमस्ति, अपादानमस्ति, गंगातीरे इति अधिकरणमपि अस्ति।
एवं तत्र भवति। तदेव तत्र लिखितमस्ति अयोध्यायाः इति। इदानीं पश्यतु, अयोध्यायाः इति तत्र एकः शब्दः इतोपि अस्ति। राजा अस्ति, कस्य राजा अस्ति, कस्य राज्यस्य राजा इति प्रश्नः। तर्हि तस्य उत्तरम् उक्तम् अयोध्यायाः राजा, अयोध्यायाः राजा इति उक्तम्। तत्र पश्यतु, अयोध्यायाः इति शब्दस्य ददाति इत्यनेन सह सम्बन्धः नास्ति, अन्वयः नास्ति। अयोध्यायाः इति पदस्य राजा इति पदेन सह अन्वयः भवति। तस्मात् अयोध्यायाः इति अत्र यदस्ति शब्दः अस्ति, पदमस्ति, तद् कारकं न, तत् कारकं न। किमर्थं कारकं न? अयोध्यायाः इत्यस्य पदस्य राजा इति पदेन सह अन्वयः, न तु ददाति इति अनेन सह सम्बन्धः। तस्मात् अयोध्यायाः इति तत्र किं नास्ति, ददाति इत्यनेन सह सम्बन्धः नास्ति। पश्यतु, तस्य विभक्ति षष्ठी विभक्ति अस्ति अयोध्यायाः। तस्मादेव वयं सामान्यतः वदामः षष्ठी विभक्ति कारक विभक्ति न इति वयं सामान्येन वदामः। परन्तु कुत्रचित् प्रयोगः तत्र विशेष नियमानुसारं कुत्रचित् विशेष नियमः अस्ति। तत्र कर्तृर्थे कर्मार्थे च षष्ठी विभक्ति भवति, परन्तु सः अपवाद नियमः, सः भिन्नः विषयः। कर्तृकर्मणोः कृति इत्यादि सूत्राणि तत्र वयं कृद्योगे कर्तरि कर्मणि च षष्ठी स्यात् इत्यादि भवति, न भवति इति न, कुत्रचित् अविवक्षा भवति, तत्र भवति। परन्तु सामान्येन षष्ठी विभक्तिं वयं तत्र यदि एतादृश प्रयोगे केवलं सम्बन्धमात्र विवक्षा यत्र भवति तत्र तु कारकत्वं तस्य नास्ति, तत् कारक विभक्ति नास्ति। तत्र केवलं षष्ठी विभक्ति सम्बन्धं दर्शयति। तद्वयं यदा शेषे षष्ठी इति सूत्रस्य विवरणसन्दर्भे एतस्मिन् विषये अधिकं वयं पठामः। तर्हि अत्र पश्यतु, इदानीं कः, कां, केन, कस्मै, कस्मात्, कुत्र ददाति, अयोध्यायाः इति प्रश्नः, अयोध्यायाः राजा गां हस्तेन विप्राय गोष्ठात् गंगातीरे ददाति इति वाक्येन समाहितः भवति। अतः दानक्रियायां षडपि कारकाणि अन्वितानि भवन्ति इति स्पष्टम्। कस्य राजा इति प्रश्नस्तु अयोध्यायाः राजा इत्यनेन समाहितः भवति। अयोध्यायाः अन्वयः राज्ञि एव, न तु दानक्रियायाम्। एतत् मया प्रतिपादितम्। अयोध्यायाः अन्वयः राज्ञि भवति, तत्र यत्र राजा इति अस्ति तेन सह भवति, न तु तत्र ददाति इत्यनेन भवति। तर्हि तत्र अतः षष्ठी शेषषष्ठी इत्युच्यते, कारकं न इति उद्घोषः। तर्हि सामान्यतः वाक्ये कथं तत्र कारकाणां प्रयोगः भवति इति वयम् अत्र सामान्यतः वयं दृष्टवन्तः। एवं तस्य स्वरूपं भवति, एवं प्रयोगस्य वैशिष्ट्यं भवति। एतदेव एतस्य विस्तृतं विवरणमेव वस्तुतः किम् एतस्य कारकप्रकरणम् इत्यत्र वयं यदा पाणिनिना सूत्ररूपेण नियमरूपेण प्रतिपादितानि तान् विषयान् एव तत्र प्रतिपादितानि सन्ति। तर्हि तदेव अस्माकम् अभ्यासस्य विषयः। एतत् कारकम् इत्यस्य सामान्यं विवरणं, सामान्यं भवतः तस्य प्रयोगः कथं भवति इत्यादि विषयान् सामान्यतः कारकविषये प्रतिपाद्य तदनन्तरं वयम् इदानीं कारकप्रकरणम् इति मूलभूतं विषयं प्रति वयं यदा ओरिजिनल टेक्स्ट मध्ये वयं गच्छामः, ओरिजिनल ग्रन्थतः ग्रन्थे स्वभावद्वयं तत्र अहं वदामि। तत्र सूत्राणि कारकसूत्राणि अपि भवन्ति, तदनन्तरं तस्य विभक्तिपरिचयः अपि भवति। तत्र विशेषतया तत्र विभक्तयः तत्र एवं भवन्ति, विभक्तीनामपि वदामि। विभक्तीनां च विषयः एवमस्ति, तत्र कारकविभक्ति अपि प्रतिपाद्यते, तदनन्तरम् उपपदविभक्ति इत्यपि प्रतिपाद्यते। तत्र उभयतापि तस्य प्रतिपादनं भवति। तद् वयं यदा समयानुसारं वयं तत्र पश्यामः किं किं भवति। कारकविभक्ति इत्यपि भवति, उपपदविभक्ति इत्यपि भवति। तत्र द्विधा भवति। तत्र
विभक्तीनां प्रवृत्तौ कारकं प्राधान्यमस्ति। विभक्ति इत्युक्ते तदपि महत्त्वपूर्णमस्ति। इदानीं कारकम् इति मया प्रतिपादितं, कारकम् इति प्रतिपादनेन केवलं तद् न भवति, तत्र विभक्तिविषयेपि अस्ति। एकैकं कारकं दर्शयितुम् एकैकविभक्ति, अहं तस्मिन् विषयेपि किञ्चित् प्रतिपादयामि। तदनन्तरं वयं टेक्स्ट् मध्ये गच्छामः। एकक्षणम्। एक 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 स्लैड् चिन्वन् अस्मि अहं, निमिषद्वये अहं दर्शयामि। क्षम्यताम्। इदानीम् अहं दर्शयामि। इदानीं विभक्तीनां किञ्चित् परिचयं वयं पश्यामः। अत्र पश्यतु, एतदपि उक्त्वा वयं टेक्स्ट् मध्ये गच्छामः। विभक्तीनां प्रवृत्तौ कारकं प्राधान्यम् आवहति इति। यदा कारकविषये यदा वयं किञ्चित् प्रतिपादितवन्तः, इदानीं तत्र विभक्तीनां प्रवृत्तौ कारकं प्राधान्यम् आवहति इति उक्तं। तदनन्तरं तत्र एवमस्ति, कारकसंज्ञां पुरस्कृत्य या विभक्तिः प्रवर्तते सा कारकविभक्तिः इत्युच्यते। अत्र वयं यदा कारकप्रकरणं पठितुं गच्छामः, तत्र द्वित्रिप्रकारेण विभक्तयः भवन्ति। एकः प्रकारः कारकविभक्ति इति अस्ति। एकः प्रकारः इत्युक्ते कारकाणि पुरस्कृत्य याः विभक्तिः भवति। यदा कर्मकारकं दर्शयितुम् एका विभक्ति तत् कारकविभक्ति इति। यथा ग्रामं गच्छति इति, तत्र द्वितीया कर्मकारकसंज्ञां पुरस्कृत्य प्रवृत्ता, अतः एषा कारकविभक्ति इत्युच्यते। अनन्तरं तत्र द्वितीयप्रकारः इत्युक्ते उपपदविभक्ति इति भवति। यत्र कारकत्वस्य न प्रसक्तिः, तत्र परिगणितानां केषाञ्चन पदानाम् अर्थेन सह विभक्तेः प्रवृत्तो निमित्तं भवति। यदा हरिं विना सुखं नास्ति, तत्र विना इति शब्दस्य योगेन सुखम् इति द्वितीया। तर्हि एते वस्तुतः एतादृशविभक्तयः उपपदविभक्ति इत्युच्यते। यदा अत्र विना इत्यस्य अर्थेन युक्तः हरिः, विना इति अर्थेन योगादेव हरिशब्दस्य द्वितीया प्रवृत्ता। वयं जानीमः, नाना विना इत्यादि शब्दानां प्रयोगे अथवा सः इति शब्दस्य प्रयोगे एवं विभक्ति भवति, नमः स्वस्ति स्वाहा इत्यादीनां प्रयोगे एवं विभक्ति भवति इत्यादि यद् दृश्यते तत्सर्वम् उपपदविभक्तयः इत्युच्यते। एवं द्विप्रकारकाणि भवन्ति, अर्थात् कारकविभक्ति इति अस्ति, अनन्तरम् उपपदविभक्ति इत्यपि अस्ति। अनन्तरं तत्र पुनः पश्यतु, प्रथमायाः प्रवृत्तौ निमित्तं प्रातिपदिकार्थः संबोधनं च भवति। प्रथमा विभक्ति तत्र प्रातिपदिकार्थः, तदेव अस्माकं पुस्तकस्य आरम्भविषयः भवति। तत्र किं किं भवति? प्रथमा विभक्तौ प्रातिपदिकार्थः भवति, अनन्तरं संबोधनं च भवति, यदा उच्चैः गृहम् इत्यादि इत्यादि। अनन्तरं
षष्ठी विभक्ति अस्ति स्वस्वामी भावादि संबंधः विभक्ति प्रवृत्तौ निमित्तं भवति षष्ठी विभक्तेः तत्रापि एवं भवति तर्हि तत्र एवं तत्र प्रयोगः भवति तर्हि प्रथमा विभक्तेः निमित्तं नाम प्रातिपदिकार्थः अन्यदपि अस्ति तत् प्रतिपादयामि तदनन्तरं पुनः स्वस्वामी भावादि संबंधः विभक्ति प्रवृत्तौ एकं निमित्तं भवति षष्ठी तदनन्तरं पुनः एवमस्ति अन्यत् कारक विभक्ति उपपद विभक्ति इत्यपि अस्ति तर्हि अग्रे वयं गच्छामः चेत् कारक विभक्तयः तत्र कारकाणि वयं दृष्टवन्तः कर्तृकारकं कर्मकारकं करणकारकं तदनन्तरं सम्प्रदानम् अपादानम् अधिकरणम् इति एवं विभक्तीनामपि अस्ति कारक विभक्तयः नाम द्वितीया तृतीया चतुर्थी पञ्चमी सप्तमी एताः विभक्तयः कारक विभक्तयः द्वितीया तृतीया चतुर्थी पञ्चमी सप्तमी इति तदनन्तरं तत्र कुत्रचित् कृत्योगे कर्तरि कर्मणि च प्रवृत्तमाना इति तत्र षष्ठी अपि कुत्रचित् कारक विभक्ति भवति कुत्रचित् सर्वत्र नास्ति यत्र कर्तृकर्मणोः कृति इत्यादि नियमः अग्रे वयं पठामः तत्र षष्ठी भवति कारक विभक्ति भवति तृतीया विभक्तेः वैशिष्ट्यं नाम तृतीया विभक्ति कारकद्वयं दर्शयति तृतीया विभक्तिः कर्तरि अपि भवति करणे च प्रवर्तते अतः षट् कारकाणि भवन्ति कारक विभक्तयः पञ्च तत्र षड् कारकाणि कारक विभक्तयः पञ्च मूलतः किं किं तत्र द्वितीया तृतीया चतुर्थी पञ्चमी सप्तमी कुत्रचित् किं भवति षष्ठी कुत्रचित् सर्वत्र नास्ति पञ्च कारक विभक्तयः इति तस्मात् वयं वदामः अधिक कारकाणि षड् विभक्तयः पञ्च किमर्थम् इत्युक्ते तत्र तृतीया विभक्ति कर्तृकारकमपि दर्शयति कर्मकारकमपि दर्शयति इति उपपद विभक्तयः अपि ताः एव द्वितीया तृतीया चतुर्थी पञ्चमी षष्ठी सप्तमी अनन्तरम् इति पञ्च भवन्ति यदा कृष्णमभितः गावः अक्ष्णाकाणः सर्वेभ्यः स्वस्ति कृष्णादन्यः अयं मातरि साधुः इत्यादि इत्यादि प्रयोगाः तदेव भवन्ति तर्हि तत्र इतोपि कर्मप्रवचनीयः इत्यपि काचित् संज्ञा अस्ति कर्मप्रवचनीय विभक्तिरपि भवति यदा तत्र वृक्षं प्रति विद्योतते विद्युत् इत्यादि तद् वयं द्वितीया विभक्ति अध्ययनकाले वयं पठामः यदा कर्मप्रवचनीय संज्ञकाः इति केचन तेषामपि तर्हि अयं क्रमः एवमस्ति तत्र पाठनकाले यदा पाणिनेः क्रमः किञ्चित् भिन्नः वैयाकरणसिद्धान्तकौमुद्यां क्रमः भिन्नः एतदपि ज्ञातव्यं सूत्रे आदौ अपादानादिकारकसंज्ञां विधत्ते ध्रुवमपाये अपादानम् इत्यादि तत्र पाणिनेः सम्प्रदायः एषः प्रथमाध्यायस्य चतुर्थपादस्य चतुर्विंशतिसूत्रात् कारकाणाम् आरम्भः भवति तत्र प्रथमाध्याये चतुर्थपादे भवति कारकविवरणम् यदा अष्टाध्यायी ग्रन्थे तदनन्तरं विभक्ति कर्मणि द्वितीया इत्यादि आरभ्य तदनन्तरं पुनः विभक्तीनां तत्र तदनन्तरं पुनः उपपद विभक्ति तदनन्तरम् एवं तत्र प्रयोगाः भवन्ति तत्र एवं आदौ कारकं तदनन्तरं पुनः विभक्ति इति तर्हि किञ्चित् एकं चार्ट् इतोपि दर्शयामि अहं तत्र पश्यतु एवं क्रमः अस्ति विभक्ति द्वारा किं किं दर्शयति तत्र किं किम् अस्ति विभक्ति द्वारा कारकम् इति दर्शयति अनन्तरं विभक्ति पुनः किमस्ति पदार्थयोगे विभक्ति भवति तस्य किं वदति उपपद विभक्ति इत्युच्यते उपपद विभक्ति इत्युच्यते तदनन्तरं पुनः किं भवति प्रातिपदिकार्थः इति तत्र भवति विभक्ति तदनन्तरं स्वस्वामी भावादि सम्बन्धं दर्शयितुं विभक्ति अनन्तरं कर्मप्रवचनीयादिकं दर्शयितुं विभक्ति इति विभक्ति एतत् पञ्च विषयान् तत्र दर्शयति कारक विभक्ति उपपद विभक्ति प्रातिपदिकार्थं दर्शयति विभक्ति द्वारा प्रथमा स्वस्वामी भावादि संबंधं दर्शयितुं विभक्ति भवति षष्ठी तदनन्तरं कर्मप्रवचनीय विभक्तयः अपि भवन्ति कुत्रचित् तद् द्वितीया भवति पञ्चमी भवति इति द्वित्रि विभक्तः एवं कारकम् इति किमस्ति अनन्तरं विभक्ति इति किमस्ति इति संक्षिप्तरूपेण अत्र मया प्रतिपादितम् तदनन्तरं वस्तुतः इदानीम् एतावदस्ति अस्माकं
अस्माकं मुख्य एकं प्राथमिकं विवरणं कारकम् इति किं, कति कारकाणि, कारकाणां कारकस्य विवक्षा, कारकस्य किं, कारकलक्षणं किमस्ति तत् प्रतिपादितं मया। तदनन्तरं विभक्ति कथं भवति, विभक्तीनां कारकेण सह कारकैः सह कथं सम्बन्धः, विभक्तयः कति प्रकाराः सन्ति इत्यादि इत्यादि तत्र मया इदानीं प्रतिपादितमस्ति। एतावत् प्रतिपाद्य इदानीं वयं तत्र अस्माकम् एतदस्ति अस्माकम् अध्ययनस्य विषयः, एतद् अस्माकम् अध्ययनस्य विषयः अस्ति। इतः वस्तुतः मूलतः मूलग्रन्थस्य अध्ययनम् इतः आरभते। तत्र कारकप्रकरणम् इति अस्ति। पूर्वमुक्तं मया तत्र विभक्तीनामपि भवति, यत्र कारकं विना केवल विभक्ति प्रतिपादनीयमस्ति तत्र विभक्ति एव प्रतिपादयति, यत्र कारकमस्ति तत्र कारकं प्रथमं प्रतिपादयति, तदनन्तरं तत्सम्बन्धी विभक्ति प्रतिपादनं भवति इति सम्प्रदायः आचार्यस्य। यत्र कारकं नास्ति, साक्षात् अस्ति, तर्हि तत्र विभक्तिरेव प्रथमं प्रतिपादयति। यदा अत्र पश्यतु, अत्र प्रथमा विभक्तिमेव दर्शयति, तत्र प्रथमा विभक्ति कुत्र प्रयुज्यते, कस्मिन् अर्थे प्रयुज्यते इति साक्षात् आचार्यः तत्र प्रयुज्यते। यदि कर्मकारकविषयम् आगच्छति तत्र द्वितीयविषयम् आगच्छति, कर्मणि द्वितीय इति अस्ति, परन्तु तत्र प्रथमम् आचार्यः कारकं प्रतिपादयति, कारकं प्रतिपाद्य तदनन्तरं विभक्तिं प्रतिपादयति इति आचार्यस्य लघु वैयाकरणसिद्धान्तकौमुदीकारस्य प्रकरणस्य विवरणस्य सम्प्रदायः। तर्हि तत्र इदानीम् एतदेव पुस्तकमस्ति भवतां हस्ते, एतस्य PDF स्यात्, वयं गणे स्थापितवन्तः, जनाः बहु गणे योजितवन्तः, परन्तु वर्गे तु कोऽपि न दृश्यते। गणे केवलं नाम स्थापयति इति कृत्वा अध्ययनं न भवति इति अहं सर्वदा वदामि। एक धारणा अस्ति, एक गणः भवति, तत्र नाम योजयति चेत् सर्वेषामेव विचारः तेन कारणेन वयं पठामः इति, तथा किमपि न भवति। यथा पठनाय किञ्चित् कष्टता अस्ति, गुरुकुलक्लिष्टो मुरारिकवि इति तत्र प्रसिद्धं, कष्टता अनुभोक्तव्या भवति, तथा अध्ययनं भवति। बहु बहु महान् श्रमः करणीयः, महतः श्रमस्य अन्ते एव ज्ञानप्राप्तिः भवति। अथ कारकप्रकरणम् इति अस्ति, अथ प्रथमा विभक्ति इति अस्ति। प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इति तत्र प्रथमं तत्र सूत्रमस्ति। किमस्ति? प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इति अस्ति। प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इति अष्टाध्यायी द्वितीयाध्यायस्य तृतीयपादस्य 46तमं सूत्रं पश्यतु। तत्र 2, 3, 46 इति सूत्रसंख्या। अत्र अध्यायानां किञ्चित् परिवर्तनं भवति। यत्र वयं कारकम् आगच्छामः तर्हि प्रथमाध्यायं प्रति गच्छामः, अनन्तरं विभक्ति भवति तत् सामान्यतः द्वितीयाध्यायं प्रति गच्छामः इति किञ्चित् अष्टाध्यायी ग्रन्थे अध्यायपरिवर्तनं भवति। यदा वयं स्त्रीप्रत्ययप्रकरणं पठामः, कृतन्तप्रकरणं पठामः, तद्धितप्रकरणं पठामः, तद् एकमेव अध्यायं चलति। अत्र तथा नास्ति, किञ्चित् अस्माभिः इतस्ततः द्रष्टव्यं भवति। तर्हि प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इति तत्र प्रथमं सूत्रं पदद्वयम् अस्ति। अत्र प्रथमं पदमस्ति तत्र प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे इति मात्रा शब्दः अन्ते अस्ति। तत्र समासः द्वन्द्वसमासः, तत्र प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे इति तस्य सप्तमी एकवचनम् अस्ति। यदा वयं पठामः तत्र अस्माभिः तत्र सूत्रे उक्तानां शब्दानां विभक्ति परिचयः आवश्यकः, तदा एव वयम् अन्वयं कर्तुं शक्नुमः सूत्रे। अनन्तरं सूत्रेषु यदा पदानि पूर्णानि न सन्ति, सूत्रेषु अदृष्टं पदं सूत्रान्तरात् अनुवर्तनीयं सर्वत्र इति अनुवृत्तिम् अपि वयं दर्शयामः। तत्र प्रातिपदिकार्थम् अर्थ लिंग परिमाण वचन मात्रे इति सप्तमी एकवचनं, प्रथमा इति तत्र प्रथमा एकवचनम् इति शब्दद्वयं। प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इति तत्र प्रातिपदिकार्थः। तदनन्तरं प्रातिपदिकार्थः इति तदेकैकस्य विवरणम् अहं करिष्यामि। प्रातिपदिकार्थे प्रथमा भवति,
लिङ्गं दर्शयितुं लिङ्गमात्रे लिङ्गमात्राद्य आधिक्ये इति वदति। किमर्थं लिङ्गमात्राद्य आधिक्ये इति वदति तदहं प्रतिपादयिष्यामि। लिङ्गं लिङ्गार्थं परिमाणमपि दर्शयितुं प्रथमा विभक्ति भवति। परिमाणं दर्शयति। परिमाणं नाम मापः इति, मापनं यदस्ति यथा द्रोणः इत्यादि वयं पश्यामः। एकैकं शब्दं तस्य उदाहरणेन सह वयं तत्र पश्यामः। वचनं वचनमपि दर्शयितुं वचनार्थमपि तत्र किं भवति, प्रथमा विभक्ति भवति। वचनमात्रे प्रथमा इति तत्र एवं मात्रा शब्दस्य सर्वत्र तत्र अन्वयः भवति। तत् कथम् अन्वयः भवति इति मात्रा शब्दस्य प्रत्येकम् अन्वयः इति वयं सिद्धान्तकौमुद्याः अर्थं पश्यामः। तदनन्तरं वयं तत्र अन्वयं कुर्मः। तर्हि केवलम् अद्य सूत्रस्य वाचनम् अभवत्, विवरणं न अभवत्। एतद् विवरणं नास्ति, केवलं सूत्रवाचनं। प्रातिपदिकार्थ लिङ्ग परिमाण वचन मात्रे प्रथमा इति सूत्रम्। एतस्य सूत्रस्य विवरणेन सह वयम् अग्रिमवर्गे मिलामः। अद्यतनवर्गः अत्र समाप्तः। शान्तिमन्त्रेण सह शान्तिमन्त्रेण अलं कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ